श्रूयते महोदय। राम राम महोदय। येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरस्सां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। विहान अस्ति वा? अथ पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः। मतुवसोरुसम्बुद्धौ छन्दसि मतुवसोरुसम्बुद्धौ छन्दसि मतुवसोरुसम्बुद्धौ छन्दसि अत्रानुनासिकः पूर्वस्य तु वा अत्रानुनासिकः पूर्वस्य तु वा अत्रानुनासिकः पूर्वस्य तु वा आतोटि नित्यम् आतोटि नित्यम् आतोटि नित्यम् अनुनासिकात् परोऽनुस्वारः अनुनासिकात् परोऽनुस्वारः अनुनासिकात् परोऽनुस्वारः समस्सुटि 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 पुमः खय्यं परे पुमः खय्यं परे पुमः खय्यं परे नश्छव्यप्रशान् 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 उभयथर्क्षु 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 दीर्घादटि समानपादे दीर्घादटि समानपादे दीर्घादटि समानपादे नृन्पे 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 स्वतवान् पायौ स्वतवान् पायौ स्वतवान् पायौ कानां व्रेडिते कानां रेडिते कानां रेडिते ढोढे लोपः ढोढे लोपः ढोढे लोपः रोरि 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 खरवसानयोर्विसर्जनीयः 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 रोस्सुपि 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 भो भगो अघो अपूर्वस्य योषि भो भगो अघो अपूर्वस्य योषि भो भगो अघो अपूर्वस्य योषि व्योर्लघुप्रयत्नतरः शाकटायनस्य योर्लघुप्रयत्नतरः शाकटायनस्य योर्लघुप्रयत्नतरः शाकटायनस्य लोपः शाकल्यस्य लोपः शाकल्यस्य लोपः शाकल्यस्य ओतोगार्ग्यस्य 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 ऊञ्चपदे उञ्चपदे उञ्चपदे हलिसर्वेषाम् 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 मोनुस्वारः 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 नश्चापदान्तस्य झलि नश्चापदान्तस्य झलि नश्चापदान्तस्य झलि मोराजिसमः क्वौ मोराजिसमः क्वौ मोराजिसमः क्वौ हेमपरे वा हेमपरे वा हेमपरे वा न परेणः न परेणः न परेणः ह्नोः टुक्टुक्षरि णोः कुक्टुक्षरि णोः कुक्टुक्षरि डस्सि धुट् डस्सि धुट्
डसि धुट् दश्च नश्च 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 शितुक् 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 नमो ह्रस्वादचि नित्यम् नमो ह्रस्वादचि नमो नित्यं नमो ह्रस्वादचि नमो नित्यं मयज्ञो भोव मय उञो भोव मय उञो भोव विसर्जनीयस्य सः विसर्जनीयस्य सः विसर्जनीयस्य सः शर्परे विसर्जनीयः शर्परे विसर्जनीयः शर्परे विसर्जनीयः वाशरी वाशरि वाशरि कुप्पोः कः पौच कुप्पोः कः पौच कुप्पोः कः पौच सोपदादौ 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 इणशः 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 नमस्पुरसोर्गत्योः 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 ईदूतुबधस्य च प्रत्ययस्य इदुदुपधस्य च प्रत्ययस्य इदुदुपधस्य च प्रत्ययस्य तिरसोऽन्यतरस्याम् तिरसोऽन्यतरस्यां तिरसोऽन्यतरस्यां द्विस्त्रिश्चतुरिति कृत्वोऽर्थे द्विस्त्रिश्चतुरिति कृत्वोऽर्थे द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इषुसोः सामर्थ्ये इषुसोः सामर्थ्ये इषुसोः सामर्थ्ये नित्यं समासेनुत्तरपदस्थस्य नित्यं समासेनुत्तरपदस्थस्य नित्यं समासेनुत्तरपदस्थस्य अतः कृकमिकंसकुम्भपात्रकुशाकर्णीष्वनव्ययस्य अतः कृकमिकंसकुम्भपात्रकुशाकर्णीष्वनव्ययस्य अतः कृकमिकंसकुम्भपात्रकुशाकर्णीष्वनव्ययस्य अधः शिरसि पदे अधः शिरसि पदे अधः शिरसि पदे कस्कादिषु च कस्कादिषु च कस्कादिषु च छन्दसि वा प्राम्रेडितयोः छन्दसि वा प्राम्रेडितयोः छन्दसि वा प्राम्रेडितयोः कः करत्करति कृधिकृतेष्वनदितेः कः करत्करति कृधि कृतेष्वनदितेः कः करत्करति कृधि कृतेष्वनदितेः पञ्चम्याः परावध्यर्थे पञ्चम्याः परावध्यर्थे पञ्चम्याः परावध्यर्थे पातौ च बहुलम् पातौ च बहुलं पातौ च बहुलं षष्ठ्याः पतिपुत्रपृष्ठपारपदपयस्पोषेषु षष्ठ्याः पतिपुत्रपृष्ठपारपदपयस्पोषेषु षष्ठ्याः पतिपुत्रपृष्ठपारपदपयस्पोषेषु इडायावा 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 अपदान्तस्य मूर्धन्यः अपदान्तस्य मूर्धन्यः अपदान्तस्य मूर्धन्यः सहेस्साडः सः सहेस्साडः सः सहेस्साडः सः इण्कोः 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 नुं विसर्जनीयशत्यवायेऽपि नुं विसर्जनीयशर्व्यवायेऽपि नुं विसर्जनीयशर्व्यवायेऽपि आदेशप्रत्यययोः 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 शासिवसिघसीनां च शासिवसिघसीनां च शासिवसिघसीनां च स्तौतिन्योरेव षण्यभ्यासात् स्तौतिन्योरेव षण्यभ्यासात् स्तौतिन्योरेव षण्यभ्यासात् सस्विदस्विद सस्विदि
सस्विति स्वदि सहीनाञ्च सस्विधि स्वधि सहीनाञ्च सस्विधि सहीनाञ्च प्राक्सिदाडड्व्यवायेऽपि प्राक्षितादड्व्यवायेऽपि प्राक्षितादड्व्यवायेऽपि स्थादिष्वभ्यासेन चाभ्यासस्य स्थादिष्वभ्यासेन चाभ्यासस्य स्थादिष्वभ्यासेन चाभ्यासस्य उपसर्गात् सुनोति सुवतिस्यति स्तौति स्तोभति स्थासेन जसेधसि च सञ्जस्वञ्जाम् उपसर्गात् सुनोति सुवतिष्यति स्तौति स्तोभति स्थासेन यसेधसि च सञ्जस्वञ्जाम् उपसर्गात् सुनोति सुवतिष्यति स्तौति स्तोभति स्थासेन यसेधसि च सञ्जस्वञ्जाम् पुनः वदतु उपसर्गात् सुनोति सुवतिष्यति स्तौति स्तोभति स्थासेन यसेधसि च सञ्जस्वञ्जाम् मध्ये तत्र विरामः मास्तु उपसर्गात् सुनोति सुवतिस्यति स्तौति स्तोभति स्थासेन यसेधसि च सञ्जस्वञ्जाम् उपसर्गात् सुनोति सुवतिष्यति स्तौति स्तोभति स्थासेन यसेधसि च सञ्जस्वञ्जाम् उपसर्गात् सुनोति सुवतिष्यति स्तौति स्तोभति स्थासेन यसेधसि च सञ्जस्वञ्जाम् सदिरप्रतेः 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 स्तम्भेः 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 अवाच्चालम्बनाविदूर्ययोः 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 वेश्चस्वनो भोजने वेश्चस्वनो भोजने वेश्चस्वनो भोजने परिनिविभ्य सेवसितसजसि सजसि सिबुसः परिनिविभ्य सेवसितसजसिबुसः सुट्स्तुस्वञ्जाम् परिनिविभ्य सेवसितसयसि वुसः सुष्टुस्वञ्जाम् परिनिविभ्य सेवसितसयसि वुसः सुष्टुस्वञ्जाम् शिवादीनां वाड्व्यवायेऽपि शिवादीनां वाड्व्यवायेऽपि शिवादीनां वाड्व्यवायेऽपि अनुविपर्यभिनिभ्यः स्यन्दतेरप्राणिषु अनुविपर्यभिनिभ्यस्यन्दतेरप्राणिषु अनुविपर्यभिनिभ्यस्यन्दतेरप्राणिषु वेस्कन्देरनिष्ठायाम् वेस्कन्देरनिष्ठायां वेस्कन्देरनिष्ठायाम् परेश्च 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 परिस्कन्दः प्राच्यभरतेषु परिस्कन्दः प्राच्यभरतेषु परिस्कन्दः प्राच्यभरतेषु स्फुरति स्फुलत्योर्निनिविभ्यः स्फुरति निर्निविभ्यः स्फुरति स्फुलत्योर्निर्निविभ्यः स्फुरति स्फुलत्योर्निर्निविभ्यः वेस्कभ्नातेर्नित्यम् वेस्कभ्नातेर्नित्यं वेस्कभ्नातेर्नित्यम् इणशीध्वं लुङ्लिटान् धोङ्गात् इणशीध्वं लुङ्लिटान् धोङ्गात् इणशीध्वं लुङ्लिटान् धोङ्गात् विभाषेटः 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 समासेऽङ्गुलेः सङ्गः समासेऽङ्गुलेः सङ्गः समासेऽङ्गुलेः सङ्गः भीरोस्थानम् भीरोस्थानं भीरोस्थानम् अग्नेस्तुत्स्तोमसोमाः अग्नेस्तुत्स्तोमसोमाः अग्नेस्तुत्स्तोमसोमाः
मातृपितृभ्यां स्वसा मा न ज्योतिरायुष ज्योतिरायुषस्तोमः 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 मातृपितृभ्यां स्वसा मातृपितृभ्यां स्वसा मातृपितृभ्यां स्वसा मातुः पितुर्भ्यामन्यतरस्याम् मातुः पितुर्भ्यामन्यतरस्यां मातुः पितुर्भ्यामन्यतरस्याम् अभिनिसस्तनः शब्दसंज्ञायाम् अभिनिसस्तनः शब्दसंज्ञायाम् अभिनिसस्तनः शब्दसंज्ञायाम् उपसर्गप्रादुर्भ्यामस्तित्यच् परः उपसर्गप्रादुर्भ्यामस्तिर्यच् परः उपसर्गप्रादुर्भ्यामस्तिर्यच् परः सुविनिर्दुर्भ्यः सुविनुर् सुविनिर्दुर्भ्यः सुपिसूतिसमाः सुविनिर्दुर्भ्यः सुपिसूति समाः सुविनिर्दुर्भ्यः सुपिसूति समाः निनदीभ्यां स्नातेः कौशले निनदीभ्यां स्नातेः कौशले निनदीभ्यां स्नातेः कौशले ओके सूत्रं सूत्रं प्रतिष्णातं सूत्रं प्रतिष्णातं सूत्रं प्रतिष्णातं कपिष्ठलो गोत्रे कपिष्ठलो गोत्रे कपिष्ठलो गोत्रे पृष्ठोग्रगामिनि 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 वृक्षासनजोर्तिष्ठरः वृक्षासनयोर्विष्टरः वृक्षासनयोर्विष्टरः छन्दोनाम्नि च छन्दोनाम्नि च छन्दोनाम्नि च गवियुधिभ्यां स्थिरः गवियुधिभ्यां स्थिरः गवियुधिभ्यां स्थिरः विकुशमिपरिभ्यः स्थलम् विकुशमिपरिभ्यः स्थलं विकुशमिपरिभ्यः स्थलम् अम्बाम्बको भूमिसव्यापद्वित्रि कुशे कुशङ्क्व एकं क्षणं जस्ट् गिव् मी अ ब्रेक् रावण दृश्यते वा अमर्ण दृश्यते अम्बाम्बको भूमिसव्यापद्वित्रिकुशे कुशङ्क्वगुं क्वङ्गुमञ्जिपुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्थः अम्बाम्बगो भूमि सव्यापद्वित्रिकुशे कुशङ्क्वङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्तः अम्बाम्बगो भूमि सव्यापद्वित्रिकुशे कुशङ्क्वङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्तः सुषामादिषु च सुषामादिषु च एति संज्ञायाम् एति संज्ञायामगात् एति संज्ञायामगात् एति संज्ञायामगात् नक्षत्राद्वा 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 ह्रस्वात्तादौ दद्धिते ह्रस्वात्तादौ तद्धिते ह्रस्वात्तादौ तद्धिते निसस्तपतावनासेवने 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 युष्मत्तत्ततक्षुष्वन्तः पादम् युष्मत्तत्ततक्षुष्वन्तः पादम् युष्मत्तत्ततक्षुष्वन्तः पादम् यजुष्येकेषाम् यजुष्येकेषाम् ओम् स्तुतस्तोमयोश्छन्दसि स्तुतस्तोमयोश्छन्दसि स्तुतस्तोमयोश्छन्दसि
पूर्वपदात् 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 सुञः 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 सनोतेरनः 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 सहेः पृतनत्ताभ्यं च सहे पृतनर्ताभ्यां च सहे पृतनर्ताभ्यां च नरपरसृपिसृजिस्पृशिस्पृहि सवनादीनां नरपरसृपि सृजि स्पृशि स्पृहि सवनादीनां नरपरसृपि सृजि स्पृशि स्पृहि सवनादीनां सात्पदाद्योः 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 सिचो यङि सिचो यङि स्वेधतेर्गतौ सेधतेर्गतौ सेधतेर्गतौ प्रतिस्तब्धनिस्तब्धौ च प्रतिस्तब्धनिस्तब्धौ च प्रतिस्तब्धनिस्तब्धौ च सोढः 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 स्तम्भुसिबुसहाञ्चङि स्तम्भुसिवुसहाञ्चङि स्तम्भुसिवुसहाञ्चङि सुनोतेऽस्य सनोः चुनोते सुनोतेस्य सनोः सुनोतेस्य सनोः सदेः परस्य लिटि सदेव परस्य लिटि सदेव परस्य लिटि निव्यभिभ्योऽड्व्यवायेवाच्छन्दसि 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 मतुवसोरु मतुवसोरुञ्च इतुदुबधस्य स्तौतिण्योर्भीरोर्हस्सात्तादौ तादौ एकोनविंशतिः मतुवसोरिञ्चैदुदुपधस्य स्तौतिण्योर्भीरोर्ह्रस्वात्तादौ एकोनविंशतिः मतुवसोरिञ्चैदु इदुदुपधस्य स्तौतिण्योर्भीरोर्ह्रस्वात्तादौ एकोनविंशतिः इति पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः धन्यवादाः Vihan. Now we will revise the previous pada. Those who like to chant, kindly raise a hand. Muthu Lakshmi. नमस्ते आचार्य आरम्भं करोमि वा करोतु अथ पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः पूर्वत्रा सिद्धं न लोपः सुप्स्वरसंज्ञातुग्विधिषु कृति नमुने उदात्तस्वरितयोर्यणस्वरितोऽनुदात्तस्य एकादेश उदात्ते नोदात्तः स्वरितो वानुदात्ते पदादौ न लोपः प्रातिपदिकान्तस्य नङिः सम्बुद्ध्योः मादुपधस्य मतोर्वो यवादिभ्यः झयः संज्ञायाम् आसन्दीवदष्ठीवच्चक्रीवत् कक्षीवद्रुमण्वच्चर्मण्वति उदन्वानुदधौ च राजन्वांसौराज्ये छन्दसीरः अनोनुट नाद्घस्य कृपोरोलः उपसर्गस्यायत्तौ ग्रोयङि अचिविभाषा परे नेक्स्ट हेमावती शंकर अस्तु
अचिविभाषा परेश गाङ्कयोः संयोगान्तस्य लोपः रात्सस्य धिच झलो झलि ह्रस्वादङ्गात् इट ईटि स्को संयोगाद्योरन्ते च चोः कुः होढः दादेर्दाथोर्घः वादृह मुहष्णुः स्नुहष्णिहां नहो धः आहस्थः व्रश्च व्रश्च ब्रज सृज मृज यज राज ब्राज चशांशः एकाचो बशो भष झषन्तस्य स्थवोः ददस्ततोश्च झलाञ्जशोन्ते जशस्ततोर्धोधः षडोः कस्सी रदाभ्यां निष्ठातो नः पूर्वस्य च दः संयोः धन्यवादः महोदय। Yes, Venkataraman. जशस्ततो गोदः षडोह कहसि रदाभ्यां निष्ठोतो नः पूर्वस्य च दः संयोगादेरातो धातोर्यन्वतः वादिभ्यः वोदितश्च क्षियोदीर्घात् स्पर्शे अंचोनपादेन दिवो विजिगीषायां निर्वाणो वाते सुषः कः पचोवः क्षयो मः प्रस्योन्यतरस्याम् अनुपसर्गात् कुल्लक्षीब कृशोल्लागाः नुद विदोन्त ग्रा क्रीब्योन्य तरस्यां नद्या मूर्छि मदां वित्तो भोग प्रत्ययोः वित्तं ऋणमाद मन्नये नसत्ते विषत्ता प्रातूत सूत गत्ता निच्छन्दसि पिन् प्रत्ययत्य कुशेर्वा धातोः। धन्यवादः। धन्यवादाः। जानकी राजाराम। नमस्ते महोदय। असक्त निषत्तानुत्त प्रतूर्त सूर्त दूर्तानि छन्दसि क्विन् प्रत्ययस्य कुकु नशेर्वा मोनो धातुः गोश्च ससजुषोरुः अभयाश्वेतवाः पुरोडाश्च अहन् अम्नरूधरविरुत्युभयथा छन्दसि भुवश्च महाव्याकृतेः वसुस्रंसु त्वं स्वन् दुहां दः तिप्यनस्तेः सिपिधाथोरुर्वा दश्च वोरुपधाया दीर्घ इकः हलि च उपधायाञ्च नभकुर्चुराम् हतसोसेर्दादूदोमः दो मह एव खलु महोदय ओके महा एत ईद बहुवचने वाक्यस्य टेः प्लुत उदात्तः प्रत्यभिवादे शूद्रे दूराधूते च हैहे प्रयोगे हैहयोः गुरोरनृतो अनन्त्यस्याप्येकैकस्य प्राचा ओमभ्यादाने ये यज्ञकर्मणि प्रणवष्टेः याज्यान्तः ब्रूहि प्रेष्य श्रौषड्वौषडावहा नाम देहे अग्नि प्रेषणे परस्य च
विभाषा पृष्ठ प्रतिवचनेः निगृह्यानुयोगे च आम्रेडितं भर्त्सने अङ्गयुक्तं तिङाकाङ्क्षं विचार्यमाणानां पूर्वं तु भाषायां प्रतिश्रवणे च अनुदातं प्रश्नान्ताभिपूजितयोः चिदिति चोपमार्थे प्रयुज्यमाने उपरिस्पिधासीदिति च स्वरितमाम्रेडितये सूया सम्मतिकोपकुत्सनेषु क्षियाश्रीप्रयुषेषु तिङाकाङ्क्षम् अनन्तस्यापि प्रश्नाख्यानयोः प्लुतावैश्च इदुतौ ते चोप्रगृह्यास्याधूराधूते पूर्वस्यार्धस्यादुत्तरस्य दुतौ तयोर्यिवावचि संहितायाम् पूर्वत्र अचिषडोर्न सत्त एत छिदित्यष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। नमस्ते महोदय। सम्यक् उक्तं, धन्यवादाः। सन्दालपद्मावती भगिनी, क्षम्यतां, अथ पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। पूर्वत्र सिद्धं न लोप सुप्स्वर संज्ञातु विदिषु कृति न मुने उदात्त स्वरितयोर्यणः न स्वरितोनुदात्तस्य एकाशेष एकादेश उदात्तेनोदात्तः स्वरितो वा नुदात्ते पदादौ न लोप प्रातिपदिकान्तस्य नानि सम्बुद्ध्योः मादुपदायाश्च मतोर्वायवादिभ्यः झयः संज्ञायाम् आसन्दीवदष्टीवत् चक्रीवत् कक्षीवत् द्रुमण्वत् चर्मण्वतिः उदन्वान् उददौ च राजन्वान् सौराज्ये छन्दस्सिरः अनोनुट् नाद्घस्य कृपोरोलुह उपसर्गस्य यतो ग्रोयनि अचिविभाषा परेश्च गाङ्कयोः संयोगान्तस्य लोपः रात्सस्य। धन्यवादः। कंठस्थीकृतवती एक्चुअली पूर्णं कृतं वा? आमां महोदय। मध्ये पृच्छामि वा? प्रयत्नं करोमि। पृच्छतु महोदय। होढः होडः दादेर्धातोर्गः दाते वा दृहष्णु हष्णिः नहोदः आहस्ते भ्रश्च सृज मृज याज राज ब्राजश्चशांशः एकाचो बशो बश जशन्तश्च पुनः दिवो विजिगीषायां नाम प्राप्तवती महोदय। दिवो क्षम्यता दिवो विजिगीषायां निर्वाणो वाते एक निमिष निर्वाणो वाते शतानत निर्वाणो वाते शुशक्कः सम्यक् वा न महोदय? शुशक्कः पचुवः शायो महा प्रस्त्योन्यतरस्यां नो अनुपसर्ग दश्च दश सिपि
दश्च रि उपधायाः दीर्घ इकः तत्र एव न दश्च रि उपधायाः दीर्घ इकः दश्च रि उपधायाः दीर्घ इकः हल हल हलिच उपधायाश्च उपधायाश्च न बकुश्चुराम् अदसो से धातो दोमः सम्यक् वा अधसोसे धातु दोमः दोमः अससे अदसो से दादो दादु दोमः अदसे दादो अनन्त्यस्यापि अनन्तस्यापि न अनन्त्यस्यापि अनन्त्यस्यापि तस्यापि न नागच्छति महोदय शियाशीः प्रैषेषु एण्डिङ्ग् आगच्छति क्रियाशीति अनन्त्यस्यापि प्रश्नाख्यानयोः एवं येन अनन्तस्यापि प्रश्नाख्यानयोः 105 अनन्तस्यापि प्रश्नाख्यानयोः अनन्तस्यापि प्रश्नाख्यानयोः प्लुतावै चिदूतो तत्र एव न सम्यक् प्लुतावैयुदूतौ येचो प्रगृह्यस्य दूराद्धूते पूर्वस्यार्थस्यादुत्तरस्येदुतौ तु तयोर्व्यावचि संहितायां नु पूर्वत्राचि पुरुताशि षडो नसत्ते तीच् नसत्तै ईच् नसत्तैतन पूर्वत्राचि षडोर नसत्तेतैच् चिदित्यष्टो क्षम्यतां महोदय चिन्ता नास्ति सम्यक् उक्तम् अथवा अभ्यासः करणीयः आम् आम् सम्यक् उत्तमः प्रयासः एवमेव अनुवर्तताम् अस्तु नमस्ते महोदय अहमपि सर्वं कण्ठस्थी कृतवती कण्ठस्थी कृतवती वा एवं वा अहम् अस्तु तर्हि अग्रिम अवसरे अहं पूर्णं पृच्छामि अस्तु सुब्बलक्ष्मी भगिनी नमस्कारः आचार्य नमस्कारः 21 एकविंशति अस्तु अचिविभाष परेश्च घाङ्कयोः संयोगान्तस्य लोपः रात्सस्य धिच झलो झलि ह्रस्वादङ्गात् इट ईटि स्कोः संयोगाद्योरन्ते च चोः कुः होढः दाधेर्धातोर्घः वादृहमुहश्नुः श्निहां नहोधः आहस्तः व्रश्च भ्रश्च सृज मृज यज राज भ्राजशांशः एकाचो बशो भष् झषन्तस्य ध्वोः दतस्तथोश्च झलां जशोन्ते जशस्तथोर्धोधः षडोः कः सि रदाभ्यां निष्ठातो नः पूर्वस्य च दः संयोगादेरातो धातोर्यण्वतः ल्वादिभ्यः ओदितश्च क्षियो दीर्घात् शोस्पर्शे अञ्चोनपादानि दिवो विजिगीषायां निर्वाणो वाते शुशः कः पचो वः क्षायो मः प्रत्ययोन्यतरस्याम् अनुपसर्गात् फुल्लक्षी बकृशोल्लाघाः नुदविदोन्दत्राघ्राह्रीभ्योऽन्यतरस्याम्
नद्याख्या भ्रूमूर्च्छिमदां वित्तो प्रत्यययोः भित्तं शकलं ऋणमाध्मर्ण्ये न सत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि क्विन् धन्यवादः प्रत्ययस्य कुहु। सम्यक् उक्तं धन्यवादः धन्यवादः आचार्य। सुब्बराम नमस्कारः महोदय। नमस्कारः क्विन् प्रत्ययस्य कुः न शेर्वा मोनो धातोः मोश्च ससजुषोरुः अवयः श्वेतवा पुरोडाश्च अहन् रोसुपि अम्नरोधरवि ऋत्युभयता छन्दसि भुवश्च पुनः महाव्याहृतेः। महोदय पुनः वदतु अम्नरूधर अम्नरोध रविरित्युभयता छन्दसि अम्नरूधर वरित्ति वरित् वरित अम्नरोध रविरित् योभयथा छन्दसि रूधर वरित् रोधर वरित। ओके सर। रोधर वरित योभयथा छन्दसि भुवश्च महाव्याहृतेः वसुस्रंसुध्वंस नहुडां दः वसुस्रंसुध्वंस्व नडुहां दः तिप्यनस्तेः सिपि धातोरूर्वा दश्च रूपधाया दीर्घइकः अलिच रोरुपधाया दीर्घइकः अलिच उपधायां च नाबकुर्छुराम् अदसो सेर्धातुदोमः एतयीत् बहुवचने वाक्यस्य टे प्लुतः उदात्तः प्रत्यभिवादे शूद्रे दोराद्धूते च ऐहे प्रयोगे ऐहयोः गुरोरनृतोऽनन्त्यस्याप्येकैकस्य प्राचाम् ओमभ्यादाने ये यज्ञकर्मणि प्राणवष्टेः याज्यान्तः ब्रूहि प्रेष्य स्रौषट् वौषडावहानामादेः अग्नित् प्रेषणे परस्य च विभाषा पृष्ठप्रतिवचने हेः निगृह्यानुयोगे च आम्रेडितं भर्सने अङ्गयुक्तं तिङ् आकाङ्क्षं विचार्यमाणानाम् ओर्वन्तु भाषायां प्रतिश्रवणे च अनुदात्तं प्रश्नां ताभिपूजितयोः चिदिति चोपमार्थे प्रयुज्यमाने उपरिस्विदासीदिति च स्वरितमाम्रेडिते सूयसम्मतिकोपकुत्सनेषु क्षयाश्रीप्रैषेषु तिङ् आकाङ्क्षम् अनन्त्यस्यापि प्रश्नाख्यानयोः प्लुता वै च इदुतौ ये चोप्रगृह्य स्यादोरादूते पूर्वस्यार्थस्यादुत्तरस्योदुतौ तयोर्यवावचि संहितायाम् पूर्वत्र अचिषडोर्नसत्त एतयीच चिद ईत्यष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। नमस्कारः। धन्यवादः महोदय। नमस्कारः धन्यवादः सम्यक् उक्तम् अस्तु अस्तु मुत्तुलक्ष्मी भगिनी अस्ति वा? आम् आचार्य। अस्तु मध्ये मध्ये पृच्छामि वा? प्रारभ्यताम्। पूर्वत्रा सिद्धं
न लोपः सुप्स्वरसंज्ञातुग्विधिषु कृतिं न मुने शर्मण्वती शर्मण्वति वा शर्मण्वती चर्मण्वति आसन्दीवदष्ठीवत् आसन्दीवदष्ठीवच्चक्रीवत्कक्षीवद्द्रुमण्वच्चर्मण्वति उदन्वानुदधौ च राजन्वान् सौराज्ये छन्दसीरः रोलः कृपो रोलः उपसर्गादायतौ उपसर्गस्यायतौ ग्रोयङि ढः ढः षढो होढः दादेर्धातोर्घः धः धः नहो नहोधः आहस्थः धि धी धि च ओ धी च झलां झलि धी च झलां झलि इति अस्ति झलां झलि वा बहुवचनमस्ति वा न जानामि झलां झलि इत्येव अहं झलो झलि ओ झलो झलि ओ झलो झलि ह्रस्वादङ्गात् इट ईटि स्को संयोगाद्योर् स्को संयोगाद्योरन्ते च लवादिभ्यः ल्वादिभ्यः ओदितश्च व्रश्च ब्रश्च सृज मृज यजर ओदितश्च ओद ओ ओदितश्च न क्षियो दीर्घात् श्यो स्पर्शे अंचो नपादाने कुहु दिवो उपु कुहु कुहु चोः कुहु होढः दादेर्धातोर्घः वाद्रुहमुह उदात्तः टेः वाक्यस्य टेः प्लुत उदात्तः टेः प्लुतौ नास्ति वा तदेव अग्रे वाक्यस्य टेः प्लुत उदात्तः प्रत्यभिवादे शूद्रे दूराद्धूते च हैहे प्रयोगे हैहयोः गुरोरनृतोऽनन्त्यस्याप्येकैकस्य प्राचाम् ओमभ्यादाने ये यज्ञकर्मणि प्रणवष्टेः याज्यान्तः ब्रूहि प्रेष्य श्रौष ईदुतौ प्लुतैवाच इदुतौ ये पुनः प्लुतैवाच इदुतौ प्लुतावै च इदुतौ प्लुतावै च इदुतौ ए ए एचो एचो प्रगृह्य स्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ तयोर्यवावचि संहितायां पूर्वत्राचिषडोर्नसत्तैत ईचिदित्यष्टौ सम्यक् उक्तम् श्रीविद्या सम्यक् अभ्यासं कृतवती वा I memorized हम्म पूर्वत्र सिद्धं
न लोपः सुस्वर संज्ञातु विधिषु कृति न मुने सम्बुद्ध्योः उदात्तस्वरितयोर्घृणस्वरि मयि सम्बुद्ध्योः मादुपधायाश्च मतो सौराज्ये repeat सौराज्ये राजन्वान् सौराज्ये यङि छन्दसीरः ग्रोयङि अचिविभाषा परेश्च ईटि घाङ्कल् ईटि अङ्गात् ह्रस्वादङ्गात् इट ईटि स्कोः संयोगाद्योरन्ते च चोः शः कुः ढः दादेर्धातोर्घः शः होढः शः दाधे शः तः आहस्थः भ्रश्च भ्रश्च सृजम् शः शः ष षण्मुख ष शङ्खश शांशः शांशः भ्रश्च भ्रश्च सृज मृज यज राज भ्राजच्छशांशः एकाचो बशो कुहु भश्छशङ्कस् कुहु चोः कुः होढः what is the sutra number of दादेर्धातो chokuhu 30 okay is there any other place where kuhu comes another place where kuhu comes there pratyayasya kuhu क्विन् प्रत्ययस्य कुः न शेर्वा मोनो धातोः मोश्च ससजुषो ahन् अहन् रोसुपि अम्नरो दश्च रोसुपि दश्च रोरुपधाया दीर्घैकः याद्यान्तः याद्यान्तः ब्रूहि प्रेष्य श्रौषड्वौषडावः नामानेः ब्रूहि पुनः पुनः ब्रूहि प्रेष्य श्रौषड्वौषडावहमानेः वहानामादेः द वहादेः अग्निप्रेषणे परस्य च विभाषा पृष्ठप्रतिवचनेः आकाङ्क्षम् अङ्गयुक्तं तिगाकाङ्क्षम् विचार्यमाणानां पूर्वन्तु भाषाय okay what is the sutra number of that What is the sutra number of that, Jesus? I started No, you said no. What is the sutra number for that? What did you say now? 98 I angayuktam think. 96 96 6 okay is there any other place where tingakankszam comes tingakankszam शियाशीः प्रैषेषु तिगाकाङ्क्षम् what is the sutra number 104 continue अनन्तस्यापि प्रश्नान् पुनः पुनः अनन्तस्यापि प्रश्नान् ताक्षानयोः प्लुता वै च इदुतौ एचोऽप्रगृह्य स्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ तयोर्युवावचि संहितायं पूर्वत्राचि षडोर्नसत्त ईच्चिदित्यष्टौ षडोर् इति पाणिनि षडोर्नसत्त षडोर्नसत्त ईच्चिदित्यष्टौ नसत्तैत ईच
न सत्तैतयीच्चिदित्यष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। अस्तु उत्तमं सम्यक् उक्तं परम् इतोपि अभ्यासः करणीयः प्राक्टिस् वेल् अस्तु we'll end this class with this येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः लोकाः समस्ताः सुखिनो भवन्तु सर्वेभ्यः धन्यवादाः धन्यवादः महोदय अग्रिमकक्षायां नमस्कारः मेलिष्यामः धन्यवादः नमस्कारः धन्यवादः राम राम राम। धन्यवादः।